ओम नैवेद्यान्त्यास्वनीयं श्री गणपत्यादि पंचदेवताभ्यो नमः। फिर तिल जो लीजिए। ओम एते जवतिला यह गच्छ यह तिष्ठत भगवते श्री विष्णवे नमः। फिर लीजिए ओम एते जवतिला भगवते श्री विष्णवे नमः। फिर लीजिए ओम एते जवतिला भगवते श्री विष्णवे नमः। जल 3 बार लीजिए। ओम इदमस्नानं भगवते श्री विष्णवे नमः। फिर लीजिए ओम इदमस्नानं भगवते श्री विष्णवे नमः। फिर लीजिए ओम इदमस्नानं भगवते श्री विष्णवे नमः। सूर्य चंदन। ओम नैवेद्यान्त्यास्वनीयं श्री गणपत्यादि पंचदेवताभ्यो नमः। फिर तिल जो लीजिए। ओम एते जवतिला यह गच्छ यह तिष्ठत भगवते श्री विष्णवे नमः। फिर लीजिए ओम एते जवतिला भगवते श्री विष्णवे नमः। फिर लीजिए ओम एते जवतिला भगवते श्री विष्णवे नमः। जल 3 बार लीजिए। ओम इदमस्नानं भगवते श्री विष्णवे नमः। फिर लीजिए ओम इदमस्नानं भगवते श्री विष्णवे नमः। फिर लीजिए ओम इदमस्नानं भगवते श्री विष्णवे नमः। सूर्य चंदन।